साल्वो भैष्मी विवाहे यदुबलविजितश्चन्द्रचूडाद्विमानम् विन्दन् सौभं समायी त्वयि वसति कुरुं त्वत्पुरीमभ्यभांषि प्रद्युम्नस्तं निरुन्धन् निखिलयदुभटैर्नग्रहीदुग्रवीर्यं कस्यामात्यं द्युमन्तं रजनि च समरसप्तविंशत्यहान्तः तावत्त्वं रामशाली त्वरितमुपगतः खण्डितप्रायसैन्यम् सौभेशं तं निरुन्दाः सचकलगिदया शार्गमभ्रंशयति मायातातं व्यहिंसीदपि तव पुरतस्तत्त्वयापि क्षणार्धं नाग्नायीत्याहुरेके तदिदमवमतं व्यास एव न्यषेधि क्षिप्त्वा सौभं गदा चूर्णितमुदकनिधौ वंशुसार्वेऽपि चक्रेणोत्कृते दन्तवक्त्र प्रसभमपि पतन्नभ्यमुञ्चद्गदान्ते कौमोदक्याहतोऽसावपि सुकृतनिरितैर्जवत्प्रापदैक्यं सर्वेषामेष पूर्वं त्वयि धृतमनसा मोक्षणार्थोऽवतारः त्वय्यायाते जाते खिल कुरु सदसि यूतके संयुतायाः क्रन्दन्त्यायाग्नसेन्याः सकुरुणमकृतासेलमानामनन्ताम् अन्नान्तप्राप्तशर्वांशजमुनि चकित द्रौपदी चिन्तितोऽथ प्राप्तः साकान्नमश्नन् मुनिगणमकृतास्तृप्तिमन्तं वनान्ते युद्धोद्योगेऽथ मन्त्रे मिलति सति वृतः फल्गुनेन त्वमेकः कौरव्ये दत्तसैन्यः करिपुरमगमो दूत्यकृत्पाण्डवार्थं भीष्मद्रोणादिमान्ये तव खलु वचने धिक्कृते कौरवेण व्यावृण्णन् विश्वरूपं मुनिसदसि पुरीं शोभयित्वा गतो भूः जिष्णोस्त्वं कृष्णसूतः खलु समरमुखे बन्धुघाते दयालुम् खिन्नं तं वीक्ष्य वीर्यं किमिदमयि सखे नित्य एकोऽयमात्मा को वद्यः कोऽत्र हन्ता तदिह वदभियं कोऽद्यमय्यर्पितात्मा धर्म्यं युद्धं चरेति प्रकृतिमनयता दर्शयन् विश्वरूपं भक्तो तं सेत भीष्मे तव धरणि भरक्षेपकृत्येकसहस्रे नित्यं नित्यं विबिन्दन् यवनिहृदययुतं प्राप्तसादे च पार्थे निःशस्वप्रतिज्ञां विजहदरिवरं धारयन् क्रोधशाली पादावन् प्राञ्जलिं तं नतशिरसमतो वीक्षमोदादपागाः युद्धे द्रोणस्य हस्ति स्थिररणभगदत्तेरितं वैष्णवासम् वक्षस्यादत्तचक्रस्थगित रविमहापादयत् सिन्धुराजं नागास्त्रे कर्णमुक्ते क्षितिमवनमयन् केवलं कृत्तमौलिं तत्रापि पार्थं किमिव न हि भवान् पाण्डवानामकार्षीत् युद्धादौ तीर्थगामी सकलो हलधरो नैमिषक्षेत्रमृच्छन् अप्रत्युत्थाय सूतक्षयकृदत सुतं तत्पदे कल्पयित्वा
यज्ञघ्नं वल्कलं पर्वणि परिदलयन् स्नाततीर्थोरणान्ते सम्प्राप्तो भीमदुर्योधनरणवशमं वीक्षयातः पुरीन्ते संसुप्तद्रौपदीयां कृपणहतधियं द्रोणिमेत्यस्य दुःख्वा तन्मुक्तं ब्राह्ममस्त्रं समवृतविजयो मौलिरत्नं च जह्रे उच्चित्यै पाण्डवानां पुनरपि च विशत्युत्तरागर्भमस्रे रक्षन्नङ्गुष्टमात्रः किल जठरमगाश्चक्रपाणिर्विभो त्वं धर्मोघं धर्मसूनो अभिददधखिलं चन्दमृत्सुस्य भीष्मः त्वां पश्यन् भक्तिभूम्नैव हि सपदि ययौ निष्कलब्रह्मभूयं संयाज्ञाताश्वमेधैः त्रिभिरतिमहितैर्धर्मजं पूर्णकामं सम्प्राप्तो द्वारकां त्वं पवनपुरपते पाहि मां सर्वरोगात्।